सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। अस्तु, वयं शत्रुप्रत्यये किं दृष्टवन्तः? नपुंसकलिङ्गे पुल्लिङ्गे कथम् अन्यविभक्तयः मध्ये कथं भवति इति वयं दृष्टवन्तः। अस्तु, पुल्लिङ्गम् अस्ति, नपुंसकलिङ्गम् अहं लिखितवती। एकनिमिषम्। अस्तु, सो पुल्लिङ्गे कथं भवति? अन्यविभक्तया मध्ये पठन्, पठन्तौ, पठन्तः, पठन्तं, पठन्तौ, पठतः, पठता, पठद्भ्यां, पठद्भिः, पठते, पठद्भ्यां, पठद्भ्यः, पठतः, पठद्भ्यां, पठद्भ्यां, पठद्भ्यः, पठतः, पठतोः, पठतां, पठति, पठतोः, पठत्सु, हे पठन्, हे पठन्तौ, हे पठन्तः इति पुल्लिङ्गे भवति। नपुंसकलिङ्गे कथं भवति? नपुंसकलिङ्गे प्रथमा द्वितीया एव किञ्चित् भिन्नः भवति। पठत्, पठति, पठन्ति, पठत्, पठति, पठन्ति। अन्य तृतीया विभक्तितः सर्वं पुल्लिङ्गवत् एव भवति किल? अस्तु, अद्य वयं शत्रुप्रत्ययः स्त्रीलिङ्गरूपं पश्यामः। शत्रुप्रत्यये स्त्रीलिङ्गशब्दः मध्ये कथं भवति इति। तत्र पठन्ति इति आगच्छति। पठन्ति, ति दीर्घं। पठन्ति, पठन्त्यौ, पठन्त्यः तादृशं प्रथमाविभक्तिमध्ये स्त्रीलिङ्गरूपं भवति। एतत् नदीशब्दं यावद्भवति तादृशमेव स्त्रीलिङ्गरूपं, शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपं नदीशब्दवत् एव भवति। यथा वयं द्रक्ष्यामः, सीता पठन्ति लिखति, सीता पठन्ति लिखति। सीता किं करोति? सीता लिखति। लिखन समये सा किं करोति? पठन्ति अपि। सा पठन्ति, समानसमये सा लिखति अपि। अस्तु, माता श्लोकं वदन्ति नमति। शत्रुप्रत्यय इत्युक्ते किं? कार्यद्वयं समानसमये भवति इत्येव किल? अत्रापि माता श्लोकं वदन्ति नमति। माता देवं नमति। समानसमये सा किं करोति? सा श्लोकमपि वदति। अस्तु वा? अतः माता श्लोकं वदन्ति नमति। बालिका धावन्ति आगच्छति। बालिका आगच्छति। कथम् आगच्छति? धावित्वा आगच्छति। अतः धावन्ति आगच्छति। I hope you understand the difference between twa and the shatru, right? Now the same sentence, if I say balika dhavitva agachati, it means what? Balika, she has run, okay? She ran, and then after finishing that work
of running, then she is coming back. Astu atra, but here what we are saying in Shatra Pratyaya, she is running and coming home. So it means she is coming home. How is she coming? She is running and coming home. Okay, that is what it means. So the dvayoho karyam samana samaye eva bhavati. अस्तु अनन्तरं कथम् एतत् स्त्रीलिङ्गरूपं वयं कथं प्राप्नुमः इति वयं द्रक्ष्यामः. पुल्लिङ्गरूपं कथं प्राप्नुमः इति वयं दृष्टवन्तः. तादृशमेव अत्र लट्लकार प्रथमपुरुष एकवचनरूपं किं भवति इति वयं प्रथमं पश्यामः. पठ् इति धातु अस्ति. पठ् इति धातोः प्रथमपुरुष एकवचनरूपं कथं भवति? लट्लकारे पठति इति भवति. अत्र पठति इति कथं विभज्य वयं पश्यामः. पठ् अधिकम् अ अधिकं ति. अत्र ति इति प्रत्ययस्य पूर्वं किं भवति? अकारः भवति. अस्तु वा? अकारः भवति. यत्र अकारः भवति तत्र शत्रुप्रत्ययान्तरूपमध्ये नकारः आगच्छति. पठन्ति इति भवति. अस्तु वा? लिख् इति धातुः अस्ति. लट्लकार प्रथमपुरुषे एकवचनरूपं कथं भवति? लिखति इति भवति. लिख् इति धातु अनन्तरम् अनन्तरं ति. अत्र ति अस्य पूर्वं किं भवति? अकारः भवति. अकारः भवति चेत् अत्र शत्रुप्रत्ययान्तरूपमध्ये नकारः आगच्छति. लिखन्ति इति रूपं भवति. अस्तु वा? दा इति धातु अस्ति. तस्य लट्लकार प्रथमपुरुषे एकवचनरूपं कथं भवति? ददाति इति. ददाति. ति दद् अधिकम् आ अधिकं ति इति भवति. ति अस्य पूर्वम् अ भवति वा आ भवति वा? अ न भवति. अत्र आ इति आगच्छति. अतः अ न भवति. अतः ददति इति शत्रुप्रत्ययान्त स्त्रीलिङ्गरूपं भवति. ददति. नकारः न आगच्छति अत्र. अस्तु वा? समानं पश्यतु. श्रु इति धातु अस्ति. तस्य लट्लकार प्रथमपुरुषे एकवचनरूपं भवति शृणोति इति. शृण् अधिकम् ओ अधिकं ति. अत्र शृण्वति इति भवति. नकारः न आगच्छति तत्र. अतः शृण्वति इति भवति. स्त्रीलिङ्गरूपम् एतादृशं भवति. अवगमनम्? अवगच्छन्ति किल? Any doubts? No. Actually, वकारः परिवर्तनं किं भगिनि? शृण्वति इति वयं वकारः. आम्, वयं दृष्टवन्तः किल कथं पुल्लिङ्गे कथं भवति इति. वयं दृष्टवन्तः कथं भवति. बहुवचनरूपं वयं दृष्टवन्तः. श्रू धातोः बहुवचनरूपं कथं भवति? प्रथमपुरुषे एकवचनं शृण्वन्ति शृण्वन्ति इति भवति किल. शृण्वन्ति. अतः तस्य पुल्लिङ्गरूपं कथं भवति? शृण्वन् किल. शृण्वन्. अतः तस्य प्रातिपदिकं किं भवति? शृण्वत् इति भवति. शृण्वत्. सो अत्रापि शृण्वत् शृण्वती इति भवति. शृण्वत् एव प्रातिपदिकमस्ति. शृण्वती इति भवति स्त्रीलिङ्गे. अवगमः? धन्यवादः. अतः एव अस्ति लिखन् इति पुल्लिङ्गे भवति. लिखन्ति इति आगच्छति. ददत् इति पुल्लिङ्गे भवति. ददति. तादृशम्. अस्तु. अनन्तरं
कथं रूपाणि भवति इति वयं द्रक्ष्यामः। शत्रुप्रत्ययः स्त्रीलिङ्गप्रथमा विशेषक्रियापदानि कथं तस्य रूपाणि भवन्ति इति वयं द्रक्ष्यामः। लट्लकार एकवचनरूपं भवति शृणोति। शत्रुप्रत्यय एकवचनं कथं भवति शृण्वति। शत्रुप्रत्यय बहुवचनं शृण्वत्यः इति। बध्नाति स्त्रीलिङ्गरूपं कथं भवति नदी शब्दवत् एव नदी नद्यौ नद्यः अतः शृण्वति शृण्वत्यः तादृशं। बध्नाति बध्नति बध्नत्यः। रोदिति रुदति रुदत्यः। शक्नोति शक्नुवति शक्नुवत्यः। जानाति जानति जानत्यः। क्रीणाति क्रीणति क्रीणत्यः। आप्नोति आप्नुवति आप्नुवत्यः। गृह्णाति गृह्णति गृह्णत्यः। ददाति ददति ददत्यः। बिभेति बिभ्यति बिभ्यत्यः। करोति कुर्वति कुर्वत्यः। शक्नोति शक्नुवति शक्नुवत्यः। अस्तु वा? एकवारं का पठति? पद्मा भगिनी पठतु पठतु। अहं पठामि। पठतु भगिनी। शृणोति शृण्वति शृण्वत्यः। बध्नाति बध्नति बध्नत्यः। रोदिति रुदति रुदत्यः। शक्नोति शक्नुवति शक्नुवत्यः। फुल्ला எல்லாமே படிக்கணுமா? पठतु पठतु भगिनी पठतु। जानाति जानति जानत्यः। क्रीणाति क्रीणति क्रीणत्यः। आप्नोति आप्नुवति आप्नुवत्यः। गृह्णाति गृह्णति गृह्णत्यः। ददाति ददति ददत्यः। बिभेति बिभ्यति बिभ्यत्यः। करोति कुर्वति कुर्वत्यः। शक्नोति शक्नुवति शक्नुवत्यः। This you should remember. Okay, all these words you should remember. Let's do a small exercise. वदति स्त्रीलिंग प्रथमा रूपं कथं भवति इति वदतु। वदन्ति वदन्ति सम्यक् वदन्ति इति। पाठयति पाठयन्ति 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 सम्यक्। अनन्तरं बध्नाति बध्नन्ति न भगिनी। बध्नाति इति आगच्छति। ति इति अस्ति किल। बध्न अनन्तरम् आ अधिकं ति। अतः निश्चयेन किं न भवति अत्र नकारः न आगच्छति। स्त्रीलिङ्गरूपे आ आगच्छति किल। बध्न प्लस् आ प्लस् ति। वदन्ति भगिनी बध्नति बध्नति बध्नन्ति नकारः न आगच्छति किल। न आगच्छति भगिनी। पाठयन्ति पाठयन्ति अत्र भवति। ति इति प्रत्ययस्य पूर्वं किं भवति अकारः एव भवति। ति दीर्घः दीर्घ आम् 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 करेक्ट्। अस्तु वदतु बध्नति कथं भवति इति। बध्नति
अस्ति। वदतु। बध्नाति इति बध्नति इति भवति किल। अनन्तरं शक्नोति कथं भवति? शक्नुवन्ति शक्नु व- शक्नुवति जा शक्नुवति सम्यक् शक्नुवति। अत्र ति इति प्रत्ययस्य पूर्वं किं भवति? ओकारः अकारः न अस्ति। अकारः भवति चेत् एतादृशं नकारः आगच्छति। वदन्ति पाठयन्ति नकारः भवति, किन्तु अकारः न भवति चेत् नकारः न आगच्छति तत्र किल। शक्नोति शक्नुवति इति। चिन्तयति चिन्तयन्ति सम्यक् सम्यक् चिन्तयन्ति। अनन्तरं चलति चलति चल- चलन्ति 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 सम्यक् चलन्ति। नकारः आगच्छति यथा अकारः चलति इति भवति। अत्रापि टङ्कनदोषमस्ति। चलति इति भवति। अस्तु। बिभेति बिभ्यति बिभ्यति सम्यक्। करोति कुर्वति कुर्वति सम्यक्। स्खलति स्खलन्ति चलन्ति स्खलन्ति बहु सम्यक्। अनन्तरं रोदिति रुदति रुदति सम्यक् रुदति इति। चिनोति चिन्वति चिन्वति ति पूर्वम् ओकारः अस्ति, अतः नकारः न भवति। चिन्वति इति सम्यक्। नयति नयन्ति नयन्ति सम्यक्। शृणोति शृण्वति शृण्वति सम्यक्। क्रीडति क्रीडन्ति क्रीडन्ति बहु सम्यक्। जानाति जानति जानति सम्यक्। आप्नोति आप्नुवति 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 सम्यक्। मिलति मिलन्ति सम्यक्। क्रीणाति क्रीणन्ति क्रीणति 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 इति भवति सम्यक्। अनन्तरम् एकमपि अभ्यासः। यथा उदाहरणं दत्तमस्ति तादृशमेव वयं करणीयम्। अध्यापिका उत्तिष्ठति पाठयति। वयं किं वदामः? अध्यापिका उत्तिष्ठन्ति पाठयति इति। लक्ष्मीः गायन्ति नृत्यति लक्ष्मीः गायन्ति नृत्यति सम्यक्। अनन्तरं राधा कृष्णं पश्यन्ति स्तुत्यति राधा कृष्णं पश्यन्ति दृश्यति सम्यक्। सुधा इति अहं लिखितवती न राधा एव। कृष्णं पश्यन्ति तुष्यति। श्रव्या मातरम् आह्वयति रोदिति। श्रव्या मातरम् आह्वयन्ति रोदिति आह्वन्तीम् आह्वयन्ति द्वितीया विभक्ति आह्वयन्ति रोदिति। अनन्तरं चारुलता उत्तरं स्मरति लिखति। चारुलता उत्तरं स्मरन्ति लिखति सम्यक्। दिव्या चिन्तयति खेदम् अनुभवति। दिव्या चिन्तयन्ति खेदम् अनुभवति अनुभवति बहु सम्यक् बहु सम्यक्।
एकनिमिषम् उत्तरमेव दास्यामि। गोपालिका क्षीरं दुहन्ति कृष्णं स्मरन्ति। कथं भवति? गोपालिकाः क्षीरं दुह्यन्तः कृष्णं स्मरन्ति। दुह्यन्त्यः कृष्णं स्मरन्ति इति सम्यक्। अतः गोपालिकाः दुह्यन्त्यः इति बहुवचनरूपं भवति। एकनिमिषम्। द्वारे कोऽपि आगच्छन्ति। एकनिमिषम्। अस्तु। द्वितीयं विद्यार्थिन्यः भगवद्गीतां जानन्ति तृप्तिं प्राप्नुवन्ति। विद्यार्थिन्यः भगवद्गीतां जानत्यः तृप्तिं प्राप्नुवन्ति। जानत्यः इति। जानति जानत्यः। बालिकाः रुदन्ति शालां गच्छन्ति। वदतु। बालिकाः रुदत्य शालां गच्छन्ति। सम्यक्। रुदत्यः विशेषक्रियापदमस्ति। रुदति इति भवति रुदत्यः। सहोदर्यः कार्यक्रमे मिलन्ति सम्भाषणं कुर्वन्ति। सहोदर्यः कार्यक्रमे मिलन्त्यः। सम्यक्। मिलन्त्यः मिलन्ति इति अस्ति। मिलति इति लट्लकार प्रथमपुरुषे एकवचनरूपं भवति। मिलति अकारः अस्ति, अतः नकारः अत्र आगच्छति। अस्तु। व्याघ्र्यः वने गर्जन्ति आहारम् अन्विष्यन्ति। कथं भवति? व्याघ्रः वने गर्जन्त्यः आहारम् अन्विष्यन्ति। अत्र व्याघ्र्यः इति भवति किल? बहुवचनरूपमस्ति। व्याघ्री नदीशब्दवत्। सम्यक्। अनन्तरम् अस्तु। स्त्रीलिङ्ग रूपं सम्यक् अवगमनं वा? अस्तु। अस्तु। सन्धि पश्यामः। अस्तु। वयं जष्ट्वसन्धि, श्चुत्वसन्धि, ष्टुत्वसन्धि वयं दृष्टवन्तः। जष्ट्वसन्धि मध्ये किं भवति? वर्गीयव्यञ्जनम् अनन्तरं मृदुव्यञ्जनं वा स्वरः भवति चेत् तृतीयवर्णः आदेशो भवति। अस्तु वा? श्चुत्वसन्धि मध्ये किं भवति? का वदति? श्चुत्वसन्धि मध्ये पूर्वपदस्य तकारः सकारः अस्ति चेत् परपदस्य शकारः चकारः अस्ति योजनेन स्थाने शकारः चावर्ग परिवर्तनम् आदेशः भवति। सम्यक्। तत्र सकारः वा तवर्गः भवति चेत् तदनन्तरं शकारः नो चेत् च वर्गः भवति चेत् सकारस्य स्थाने शकारः, तवर्गस्य स्थाने च वर्गः आदेशो भवति। अस्तु। ष्टुत्वसन्धि मध्ये किं भवति? का वदति?
ष्टुत्वसन्धि சான்ஸ்கிரிட் சொல்லுதில்ல आम् वदतु சகாரக தவர்க सम्यक् वदतु नेक्स्ट इज शकारः मध्ये टवर्गः भवति पूर्वं टकारः आदि अक्षरं सम्यक् आदि अक्षरम् इत्युक्ते किम् you say in English no problem टकारः आदि अक्षरं टकारः आदि अक्षरं टकारः no you tell it in English or in Tamil is okay இப்போ ஃபர்ஸ்ட் அக்ஷரம் வந்து ட வந்து அடுத்தது ஷகாரல வந்து ட வந்ததுன்னா சோ அந்த டவர்கள் அந்த இதுதான் வரும் ட தான் வரும் அதே மாதிரி தகாரக செகண்ட் அக்ஷரம் வரும்போது இது செகண்ட் அக்ஷரம் தான் வரும் இது எந்த பிளேஸ்ல இருக்கோ அதே பிளேஸ்ல தான் அதுவும் வரும் अत्र सकारः वा तवर्गः तदनन्तरं षकारः वा टवर्गः भवति चेत् सकारस्य स्थाने षकारः तवर्गस्य स्थाने टवर्गः आदेशो भवति अस्तु वा अनन्तरं वयं दृष्टवन्तः किम् अनुस्वारसन्धि अनुस्वारसन्धि इत्युक्ते किम् का वदति अहं प्रयत्नं करोमि वदतु कोदि भगिनी पूर्वपदस्य अन्तिम अक्षरं मकारः भवति चेत् मकारः भवति अनन्तरं व्यञ्जनं भवति चेत् मकारस्य स्थाने अनुस्वारः आगच्छति सम्यक् अनुस्वारः अत्रापि मम टङ्कनदोषं भवति स्वरः भवति चेत् मकारः एव आगच्छति सम्यक् सम्यक् अन्ते आगच्छति चेत् मकारः एव मकारः तादृशमेव अस्तु चर्त्वस्थन्धि का वदति चर्त्वस्थन्धि वर्गीयव्यञ्जनानि अनुनासिकविहाय सम्यक् अनुनासिकविहाय पूर्वपदः वर्गीयव्यञ्जनानि परपदः कर्कषव्यञ्जनानि सन्ति चेत् किं भवति अत्र योजनेन चेत् वर्गीयव्यञ्जनस्य स्थाने वर्गीयस्थाने कर्कष प्रथमवर्णः आदेशो भवति प्रथमवर्णः आदेशः वर्गीय प्रथमवर्णः आदेशो भवति आदेशः भवति बहु सम्यक् अस्तु एतावता तु वयं दृष्टवन्तः अद्य वयं परसवर्णसन्धिः पश्यामः परसवर्णसन्धिः इत्युक्ते किम् अनुस्वारसन्धि वयं दृष्टवन्तः किल तस्य अनन्तरं किं भवति अनुस्वारः भवति तस्य अनन्तरं वर्गीयव्यञ्जनं भवति चेत् किं भवति अनुस्वारस्य स्थाने तत्तत् वर्गीय पञ्चमवर्णः आदेशो भवति अस्तु वा किं भवति अत्र अनुस्वारः अस्ति पूर्वपदस्य अन्ते अनुस्वारः भवति पदमिति अहं न वक्तव्यं पूर्वम् अनुस्वारः अस्ति अनन्तरं वर्गीयव्यञ्जनं भवति किं भवति तस्य अनुस्वारस्य स्थाने तत्तत् वर्गीय पञ्चमवर्णः आदेशो भवति यथा त्वं करोति इति भवति त्वं वकारस्य अनन्तरम् अनुस्वारः अत्र अस्ति त्वम् अनन्तरं ककारः वर्गीयव्यञ्जनं क अस्ति अत्र तत् किं भवति क वर्गस्य पञ्चमवर्णः किं भवति ङ अतः त्वं करोति इति भवति अस्तु अनुस्वारात् परे
एतत् प्रथमनियमः। अनन्तरम् अनुस्वारात् परे, अनुस्वारस्य अनन्तरं य व ल भवति चेत् अनुस्वारस्य स्थाने किं भवति? ञ व ल इति आदेशो भवति। अस्तु वा? यथा ग्रामं याति इति भवति, अनुस्वारस्य स्थाने किं भवति? ञ इति भवति। ग्रामं याति, ग्राम याति इति। तवर्गात् परे अनन्तरं तृतीय नियमः तवर्गः अस्ति। तवर्गस्य अनन्तरं लकारः भवति चेत् तवर्गस्य स्थाने लकारः आदेशो भवति। अस्तु वा? तवर्गः अस्ति, अनन्तरं लकारः अस्ति, तादृशं भवति चेत् तवर्गस्य स्थाने लकारः आदेशो भवति। यथा तत् अधिकं लयः, तकारस्य स्थाने लकारस्य आदेशो भवति, अतः तल्लयः इति भवति। अस्तु वा? भगिनी परिचयपाठे यल्लिङ्गं तल्लिङ्गम् आं सम्यक् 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 वयं कृतवन्तः किल? तादृशम्। अस्तु, एकवारं पुनः पश्यामः। अनुस्वारः अस्ति, अनुस्वारात् अनन्तरं किं भवति? क वर्गः भवति चेत् ङ आगच्छति, च वर्गः भवति चेत् ञ आगच्छति। अत्र पश्यतु, अनुस्वारात् परे ट वर्गः भवति चेत् नकारः, तत् वर्गीय पञ्चमवर्णः। त वर्गः भवति चेत् नकारः, प वर्गः भवति चेत् मकारः आदेशो भवति। कस्य स्थाने? अनुस्वारस्य स्थाने। अस्तु वा? अनुस्वारात् अनन्तरं यकारः भवति चेत् ञ इति आगच्छति, वकारः भवति चेत् व इति आगच्छति, लकारः भवति चेत् ल इति आगच्छति। अस्तु वा? अनन्तरं त वर्ग त थ द ध इति भवति चेत् तस्य अनन्तरं लकारः भवति चेत् लकारः एव आदेशः भवति। नकारः भवति चेत् नकारस्य अनन्तरं लकारः भवति चेत् ल इति आगच्छति। एतत् अनुनासिकलकारः, अनुनासिकयकारः, अनुनासिकवकारः, अनुनासिकलकारः भवति। अस्तु वा? आं कोदे भगिनी वदतु। भगिनी द्वितीय उदाहरणं दर्शितवती किल भगिनी? कुत्र मा? तत्र ग्रामं याति, कथम् उच्चारणं करणीयं तत्र? य इति अनुनासिकयकारः तत्र। ग्रामयं याति, ग्रामयं याति तादृशम्। अस्तु, अनन्तरम् अग्रिम उदाहरणे लकारः इति उक्तवती किल भगिनी? अत्र एव किल? तत् अधिकं लयः तल्लयः इति। किमर्थम् अर्धल एव आगच्छति? लकारं पूर्णं न आगच्छति वा? अत्र पश्यतु, तत् इव अस्ति किल? ओके, अतः इल्। ओहो, अस्तु अस्तु भगिनि। अस्तु वा? ಇದು ಸಂಧಿ ಇತಿ ಜ್ಞಾತುಂ ವಿನಾ ಭಗವದ್ಗೀತಾ ಶ್ಲೋಕಾಯಾಂ ಉಕ್ತವन्तः। अहं पूर्वे न जानामि तत्र परसवर्णसन्धिः इति। आं भगिनि, तथैव वयं किं कुर्मः? सर्वं सन्धि प्रथमे पठामः, तदनन्तरं वयं अन्यत् सर्वं कुर्मः चेत् सम्यक् पदविच्छेदनं वा तादृशं वयं सम्यक् अवगमनं भवति अस्माकं किल? अस्तु, एतत् एकवारं पुनः अहं वदामि। अनुस्वारः पूर्वे अनुस्वारः अस्ति,
तस्य अनन्तरं क वर्गः भवति चेत् ङ, च वर्गः भवति चेत् ञ, ट वर्गः भवति चेत् न, त वर्गः भवति चेत् न, प वर्गः भवति चेत् मकारः, य भवति चेत् अनुनासिक य, व भवति चेत् अनुनासिक वकारः, ल भवति चेत् अनुनासिक लकारः। त वर्गे त थ द ध एते भवन्ति चेत् तस्य अनन्तरं लकारः भवति चेत् त थ द ध तस्य स्थाने किं भवति? लकारः आगच्छति। नकारः भवति तस्य अनन्तरं लकारः भवति चेत् अनुनासिकलकारः आगच्छति। अस्तु वा? केचन उदाहरणानि वयं पश्यामः। तम् अत्र अनुनासिकम् अधिकं डमरुकम् इति भवति। ड इति ट वर्गस्य पञ्चमवर्णः किं भवति? ट इति ट वर्गे भवति किल? ट वर्गस्य पञ्चमवर्णः किं भवति? नकारः भवति। अतः अनुस्वारस्य स्थाने वयं नकारः आदेशः भवति अत्र। तण्डमरुकम् इति, तण्डमरुकम् इति। अस्तु? अनन्तरं सञ्चारः, स अत्र अनुस्वारः अस्ति, अनन्तरं च अस्ति। अतः च वर्गस्य पञ्चमवर्णः किं भवति? ञ। अत्र अनुस्वारस्य स्थाने ञ इति आदेशो भवति। अतः सञ्चारः। अस्तु? भयम् अनन्तरं करः। अत्र अनुस्वारस्य अनन्तरं क अस्ति, क वर्गस्य पञ्चमवर्णः ङ, अतः भयङ्करः इति। अत्र अनुस्वारस्य अनन्तरं भ, भ इति प वर्गे भवति। प वर्गस्य पञ्चमवर्णः किं भवति? मकारः। अत्र सम्भवः, मकारः आगच्छति, सम्भवः। आनन्, अत्र अनुस्वारः अस्ति, अनन्तरं दकारः अस्ति। दकारः कुत्र अस्ति? त वर्गे भवति। त वर्गस्य पञ्चमवर्णः किं भवति? नकारः। अतः आनन्दः, अनुस्वारस्य स्थाने किं भवति? नकारः। आनन्दः इति। अस्तु वा? अन्य केचन अत्र कुत्रचित् स्थाने परसवर्णसन्धिः विकल्पेन भवति, कुत्रचित् स्थाने एतत् नित्यं भवति। अस्तु वा? अत्र कुत्र कुत्र विकल्पेन भवति? विकल्पेन इत्युक्ते किम्? इट् इस् आप्षनल्, इट् इस् आप्षनल्। कर्तुं शक्यते, न करोति चेदपि सम्यक् एव। अस्तु वा? अतः तादृशं विकल्पः कुत्र अस्ति? पदान्ते अनुस्वारः भवति चेत्, पदान्ते, पदान्ते इत्युक्ते पदस्य अन्ते अनुस्वारः भवति चेत् परसवर्ण करोति वा न वा इति भवन्तः एव चाय्स् अस्ति। अस्तु? न करोति चेत् अपि सम्यक् एव। एकम् उदाहरणं पश्यामः। अहम् अधिकं करोमि इति अस्ति। अहं करोमि इति वयम् एतादृशमपि लेखितुं शक्नुमः। अहं करोमि इति वयं लेखितुं शक्नुमः। नो चेत् अत्र परसवर्णसन्धिं कृत्वा अपि लेखितुं शक्नुमः। अहं करोमि इति। अस्तु? अत्र अनुस्वारः कुत्र अस्ति? पदान्ते अस्ति, पदस्य अन्ते एव अस्ति। तादृशं भवति चेत् विकल्पेन परसवर्णसन्धिः भवति। अस्तु वा? तं डमरुकम् इति भवति। अत्र तं डमरुकं, तम् इति एकपदं भवति।
पदस्य अन्ते अस्ति तं परसवर्णसन्धि कर्तुं शक्यते। करोति चेत् कथं भवति? तण्डमरुकं नकारः आगच्छति। कथं? ड इति ट वर्गे अस्ति, ट वर्गस्य पञ्चमवर्णः नकारः, अतः तण्डमरुकम् इति भवति। न करोति चेदेव अपि सम्यक् एव। कथं? तं डमरुकम् इत्यपि कोदे भगिनी वदतु। भगिनी सदैव अनुस्वारमेव आगच्छति किल भगिनी? अनुस्वारं भवति चेत् एव परसवर्णसन्धिः करणीयम्। न जानाति चेत् अपि योजयित्वा लेखितुं शक्यते वा? न जानाति चेत् इत्युक्ते परसवर्णसन्धि कथं लेखनीयम् इति न जानाति चेत् योजयित्वा पदं योजयित्वा तादृशमेव लेखितुं शक्यते वा? पदं योजयित्वा न लेखितुं शक्यते किल। अहं करोमि इति सपरेट् एव अस्ति, पृथक् एव लेखनीयम्। विहाय अधिकं विहाय आम्, तादृशमेव लेखितुं शक्यते वा? तथैव वदामि किल, विकल्पेन अस्ति। कदा विकल्पेन भवति? पदान्ते भवति चेत्, पदस्य अन्ते अनुस्वारः भवति चेत् विकल्पेन परसवर्णसन्धिः करणीया। कर्तुं शक्यते, न करोति चेत् अपि सम्यक् एव। अहम् इति एक पदमस्ति, पदस्य अन्ते एव अनुस्वारः अस्ति, अनुस्वारस्य अनन्तरं ककारः अस्ति, अतः परसवर्ण कर्तुं शक्यते। न करोति चेत् अपि अहं करोमि एतादृशं लेखितुम् अपि शक्यते, चिन्ता। मम प्रश्नः सदैव पदान्ते अनुस्वारः एव आगच्छति किल इति मम प्रश्नः। न वयं पश्यामः। अस्तु अस्तु अस्तु। एकमपि सत्यं वदति, यकारस्य अनुस्वारः अस्ति तत्र, अनन्तरं वकारः, अतः सत्यं वदति वा सत्यं वदति, एतादृशमपि लेखितुं शक्नुमः। उपसर्गः, उपसर्गे अनुस्वारः भवति चेदपि विकल्पेन भवति। उपसर्गे कथम्? उपसर्गे सम् इति एक उपसर्गः अस्ति किल, अनन्तरं चारः इति अस्ति, तत्र सञ्चारः तादृशं लेखितुं शक्यते। नो सेत् सञ्चारः इत्यपि लेखितुं शक्यते। अत्रापि विकल्पेन एव भवति। अस्तु वा? अत्र पश्यतु, एतत् पदस्य अन्ते नास्ति, एतत् उपसर्गे अस्ति। संख्या इति भवति, संख्या, सम् अधिकं ख्या, अत्र संख्या वा संख्या तादृशमपि लेखितुं शक्यते। एते विकल्पेन भवति। अनन्तरं नित्यं कदा भवति? पदमध्ये अनुस्वारः भवति चेत् नित्यं भवति। पदमध्ये भवति चेत् निश्चयेन परसवर्णसन्धिः करणीयम् एव। शं अधिकं का इति भवति, अत्र शङ्का इति लेखनीयम्। एतादृशं न लेखनीयं, शङ्का इति अनुस्वारसहितं न लेखनीयम्। अस्तु वा? अत्र परसवर्णसन्धिः करणीयम् एव, शङ्का इति भवति। अस्तु वा? अत्रापि अनुस्वारः पदान्ते एव आगच्छति किल? पदं नास्ति किल, शङ्का इति एकपदमेव। शम् इति एकपदं, का इति एकपदं नास्ति। शङ् इति एक पृथक् पृथक् पदं नास्ति, एकपदमेव। शङ्का इति एकपदमेव, तत्र अनुस्वारः न करणीयं। तथैव अत्र पश्यतु, अहम् इति एकपदमस्ति, सत्यम् इति एकपदमस्ति, तम् इति एकपदमस्ति, पृथक् एव। करोमि इति पृथक् पदमस्ति, अहम् इति पृथक् पदमस्ति, किन्तु अत्र तादृशं नास्ति। शङ्का इति एकपदमेव, यू केनाट् सेपरेट् इट्, इट् इस् वन् वर्ड्। शङ्का इति इट् इस् वन् वर्ड्। सो
when that comes, you cannot write the anuswara here. You have to make it as nga. Parasavarna sandhi nischayena karaniyam. Tatra kampate iti bhavati. Atra kampate ityeva lekhaniyam. Etadrisham na lekhaniyam. In Hindi, we would have seen many write it like this. So we have that habit. You should not write it in Sanskrit. Kampate ityukte etadrishameva lekhaniyam. Shanka iti etadrishameva lekhaniyam. Shanka iti anuswara sahitam na lekhaniyam. Astu va? Astu. Sandhi abhyasam kurmah. परसवर्ण संधि मुंडनम इति भवति. अत्र किं भवति? One more thing is, now that we are learning sandhis, parasavarna sandhi, you just have to know that in few places it is optional, in few places it is nityam. Okay? But because we are learning it now you should not make it as vikalpena. Wherever possible, you have to do the sandhi. Okay, if it is asked in the exam, you have to do the sandhi and show. You cannot say vikalpena eva bhavati atah aham na karishyami iti. Tadrisham na vadani. Astu. So here you say mundanam. Mundanam. Nakara. Nakara. So here da is where in ta varga. So you have the adesha as nakara. So it becomes mundanam iti. Samyak. Kodai bhagini. वक्रञ्चलति इञ्च च वर्गस्य पञ्चम अक्षरं. Samyak. Bahu samyak. वक्रञ्चलति. Vakrančalati. Samyak. Samlapah. Katham bhavati atra? Sallapah. Samyak. Samyak. अनुस्वारः अनन्तरं लकारः अस्ति. लकारः भवति चेत् ल इति आगच्छति. संलापः. सम्यक्. गङ्गा. कथं भवति? गङ्गा ख वर्गस्य पञ्चम अक्षरं ङ गङ्गा. गङ्गा इति. एता अत्र गंगा इति विकल्पेन भवति वा नित्यं भवति वा? नित्यं भवति. नित्यमेव भवति. नित्यमेव भवति. गंगा एतादृशम् एव लेखनीयम्. अनुस्वारसहितं न लेखनीयं. गंगा. अस्तु. शान्तः. लकारः तकारस्य न. नकारः. वर्गस्य शान्तः. सम्यक्. तवर्गः. तवर्गः अस्ति, अतः नकारः. कुत्र अस्ति? तवर्गः नकारः. अत्रापि शान्तः अपि नित्यमेव. अस्तु. कण्टकम्. नकारः भवति. कण्ठः. सम्यक्. सम्यक्. टकारस्य अन्ते नकारः अस्ति, अतः कण्टकम्. एतदपि नित्यमेव. यतः कम् इति अनुस्वारः कुत्र अस्ति? पदमध्ये एव भवति, अतः नित्यम्. अनन्तरं भवत् अधिकं लोकः. भवल्लोकः. बहु सम्यक्. भवल्लोकः. तकारः अनन्तरं लकारः, अतः लकारः आदेशो भवति. भवल्लोकः. तकारस्य स्थाने लकारः. सम्यक्. बहु सम्यक्. सं अधिकं पत्तिः. सम्पत्तिः. सम्पत्तिः. सम्यक्. पङ् अधिकम् इक्तिः. पङ्क्तिः. क वर्णस्य पञ्चम अक्षरं ङ. क वर्गस्य पञ्चम अक्षरं पङ्क्तिः इति. बहु सम्यक्. विद्वान् अधिकं लिखति.
विद्वान् लिखति लिखति अत्र पश्यतु नकारः अस्ति, नकारस्य अनन्तरं लकारः अस्ति, अतः अनुनासिकलकारस्य आदेशो भवति, विद्वान् लिखति। सम्यक्, बहु सम्यक्। अस्तु, परसवर्णसन्धि सम्यक् अवगतं वा? अस्तु, इदानीं वयम् अनुनासिकसन्धिः पश्यामः। अनन्तरम् अनुनासिकसन्धिमध्ये किं भवति? पूर्वपदस्य अन्तिमाक्षरं, दट् इस् पूर्वपदस्य अत्र पूर्वे किं भवति? पूर्वपदस्य अन्तिमाक्षरं वर्गीयव्यञ्जनं भवति, वर्गीयव्यञ्जनं भवति। तस्य अनन्तरम् अनुनासिकः आगच्छति चेत् वर्गीयव्यञ्जनस्य स्थाने तत्तत् वर्गीयपञ्चमवर्णः आदेशो भवति। ओके, वन् मोर् टैम्। पूर्वपदस्य अन्तिमाक्षरं किं भवति? वर्गीयव्यञ्जनं भवति। क वर्गः, च वर्गः, ट वर्गः, त वर्गः, प वर्गः, एते भवन्ति। तस्य अनन्तरम् अनुनासिक कोऽपि एकः अनुनासिकः भवति। तदा किं भवति? वर्गीयव्यञ्जनस्य स्थाने तत् वर्गीय पञ्चमवर्णः आदेशो भवति। अस्तु वा? कुत्र आदेशो भवति? वर्गीयव्यञ्जनस्य स्थाने एव तत्तद्वर्गीयपञ्चमवर्णः आदेशो भवति। अस्तु वा? वाक् अधिकं मयं, क इति आगच्छति। क किं भवति? क वर्गस्य वर्गीयव्यञ्जनं वर्गीयव्यञ्जनं भवति। तस्य अनन्तरं मकारः अस्ति। मकारः किं भवति? अनुनासिकः भवति। अतः क वर्गस्य अन्तिम पञ्चमवर्णः किं भवति? अतः किं भवति अत्र? वाक् अधिकं मयं, क इति ककारस्य स्थाने ङ इति आगच्छति। अतः वाङ्मयम् इति भवति। षट् अधिकं मुखः, टकारः, अहम् उक्तवती न करोतु इति। षण्मुखः, टकारः अनन्तरं मकारः, अत्र ट वर्गस्य स्थाने णकारः, षण्मुखः इति। अस्तु वा? केचन उदाहरणानि पश्यामः। दिक् अधिकं नागाः, ककारः क वर्गस्य अनन्तरं न इति अनुनासिकं भवति। अतः क वर्गस्य पञ्चमवर्णः किं भवति? ङ। अतः दिङ्नागाः इति। त्वक् अधिकं मोचनं, समानं म इति अनुनासिक अस्ति। ककारः क वर्गस्य पञ्चमवर्णः, त्वं मोचनम्। मत् अधिकं निवासः, तकारः अस्ति अनन्तरं नकारः, अतः तकारस्य स्थाने नकारः, मन्निवासः। अस्तु वा? षड् अधिकं नामानि, डकारः अस्ति, वर्गीयव्यञ्जनम् अनन्तरं न इति अनुनासिकं। ड कुत्र अस्ति? ट वर्गस्य, ट वर्गे एव भवति। अतः तत्र नकारः इति पञ्चमवर्णः भवति। ट वर्गस्य पञ्चमवर्णः नकारः, अतः षण्णामानि, डकारस्य स्थाने नकारः, षण्णामानि। तत् अधिकं नाम, नाम इति लिखितवती। तत् अधिकं नाम, तकारः अस्ति अनन्तरं नकारः अस्ति,
तकारस्य स्थाने किं भवति? नकारः। तवर्गस्य पञ्चमवर्णः नकारः अस्ति, अतः तन्नाम। अवगच्छेत् वा? अस्तु, अभ्यासः कुर्मः। तत् अधिकं निमित्तं। तन्निमित्तं। सम्यक्। तकारः तवर्गः अनन्तरं नकारः अनुनासिकम्, अतः तवर्गस्य पञ्चमवर्णः भवति नकारः, अतः तन्निमित्तं। बहु सम्यक्। विराट् नगरी। विराड नगर न भगिनी, नकारः नकारः भवति। नकारः सम्यक्। विरान् सम्यक्। नगरी विराण्नगरी। सम्यक्। दिक् अधिकं मूढः। तिङ्मूढः इङ् ककारस्य कावर्गस्य न। सम्यक्। कुत्र गच्छति? अस्तु। दिङ् मूढः। अनन्तरं मत् अधिकं नाम। मन्नाम। मन्नाम। बहु सम्यक्। मन्नाम। सम्राड् अधिकं मनसि। सम्रान् नकारः सम्राण्। नकारः। सम्रान् टवर्गः मनसि अस्ति किल? टवर्गस्य अन्तिम पञ्चमवर्णः किं नकारः। भवति? नकारः, अतः सम्राण् मनसि। एतत् नश्वरम्। एतन्नश्वरम्। एतन्नश्वरम्। तवर्गस्य अन्तिमक्षरम्। बृहत् निवासः। बृहन्निवासः। बहु सम्यक्। बृहन्निवासः। वाक् नियमः। वाङ्नियमः। अत्र विच्छेदं कृत्वा वदतु। मिक्स्ड्। पतड्डिम्बः। पतत् डिम्बः। पतत् अधिकं डिम्बः। सन्धि किम्? सन्धि किम्? डकारः अस्ति किल? ओ जष्ट्वम्। जष्ट्वम्। अनन्तरं अनन्तरं ष्टुत्वम्। सम्यक्। जष्ट्वम् जष्ट्वम् अनन्तरं भवति पतद् डिम्बः इति। डकारः इति मृदुव्यञ्जनम्, अतः पतड् डिम्बः। अनन्तरं ष्टुत्वम्। अस्तु। आनन्दः। वदतु। आनन्दः। आनन्द् अधिकं दः। दः। सन्धि किम्? अनुस्वारसन्धि। परसवर्णम्। परसवर्णसन्धि। परसवर्णः। अनुस्वारः अनन्तरं किं भवति? वर्गीयव्यञ्जनं किल? अतः परसवर्णः। धीमच्छात्रः। धीमन् प्लस् छात्रः। धीमत् प्लस् छात्रः। सन्धि किम्? ष्टुत्व। तवर्गः अस्ति, अनन्तरं च वर्गः च, अतः ष्टुत्वसन्धि। सम्यक्। विपन्निवेदनम्।
विपत् निवेदनम् अधिकं निवेदनं सम्यक् विपत् अधिकं निवेदनं वा विपत् अधिकं निवेदनमपि वक्तुं शक्यते द्वयोः सम्यक् वा भगिनि द्वयोः सम्यक् एव अस्तु परस्वर्गसन्धि परसवर्णसन्धि परसवर्ण वा किं भवति अत्र परसवर्ण वा तवर्गः अनन्तरम् अनुनासिकम् अतः सन्धि किम् अनुनासिकसन्धि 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 अस्तु वा सकृत् प्रतिज्ञः सकृत् प्रतिज्ञः चत्वसन्धि सम्यक् चर्त्वसन्धि सम्यक् सकृत् प्रतिज्ञः अत्र कर्कशव्यञ्जनं भवति दकारः अनन्तरं कर्कशव्यञ्जनम् अतः चर्त्वसन्धि सम्यक् सकृत् प्रत्ययः संलापः अधिकं लाभः सन्धि परसवर्णसन्धि अत्र अनुस्वारः भवति चेदेव परसवर्णः एव भवति अत्र परसवर्णसन्धि सम्यक् तस्मान्नीडात् तस्मात् अधिकं नीडात् तस्मात् अधिकं नीडात् सन्धि किम् सन्धिमध्ये एव भ्रमः आगच्छति भगिनि मां जानामि अनुनासिक भगिनि अनुनासिक तकारः अनन्तरम् अनुनासिक नकारः इति अनुनासिकं भवति अतः अनुनासिकसन्धिः एव हसड्डिम्भः हसत् डिम्बः हसत् प्लस् डिम्भः सम्यक् सन्धि किम् अनन्तरं मृदुव्यञ्जनम् अतः किं भवति जष्ट्वं भवति तदनन्तरं किं भवति तदनन्तरं ष्टुत्वसन्धि सम्यक् जष्ट्वं भवति अनन्तरं ष्टुत्वं भवति सम्यक् षण्णामानि षट् अधिकं नामानि किं सन्धि किम् अनुनासिकं टकारः अस्ति ट वर्गः अनन्तरम् अनुनासिक न अस्ति किल ट वर्गस्य पञ्चमवर्णः णकारः षण्णामानि अनन्तरं सुहृत् जगाम तस्य सुहृत् सन्धि वदतु जष्ट्वम् ष्टुत्वं बहु सम्यक् जष्ट्वम् अनन्तरं श्चुत्वं सम्यक् ष्टुत्वं सम्यक् अवगमनं वा कर्तुं शक्यते किल विच्छेदं कर्तुं शक्नोमि परन्तु सन्धि किम् इति सम्यक् न अवगच्छामि भगिनि सन्धि नियमः सम्यक् न प्राक्टिस् करोतु भगिनि आगच्छति प्राक्टिस् एव अभ्यासम् एतावता अभ्यासं करोति तादृशमेव तावता सम्यक् कर्तुं The hint is while separating the first letter what it is coming according to that we can write the sentence. Correct.
on splitting the first letter of the second word. Thing is, we split easily. Basing on that, because we can know write the the word. sandhi. We will split Yes. easily. But when it comes to the name of the sandhi, we will get confused. Name That of is the why, sandhi, when you little are bit. practicing itself, you should start practicing. So when we have started now, immediately you should start practicing more of all these sandhis, whatever we have done. You will always get confused between Parasa Varna Sandhi, Anunasika Sandhi, Gamudagama Sandhi, all these things, Sandhi, you will get confused. So you have to keep practicing and keep that niyamas, the rules in mind. Okay, this is what it is, like that. Otherwise it is difficult. You will get confused for sure. Astu, vayam atra samapayamah. विजया भगिनी वदतु भगिनी. प्रार्थना वदतु. सर्वे भवन्तु सुखिनः वदतु भगिनी. न श्रूयते. अहं शृणोमि वा? अहं वदामि वा भगिनि? वदतु भगिनी, वदतु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. हरिः ॐ. श्री गुरुभ्यो नमः. हरिः ॐ. सम्यक्. धन्यवादः भगिनि. धन्यवादः. क्षम्यतां भगिनि, धन्यवादः. अहं किञ्चित् विलम्बेन योजितवती, मन्दिरं गतवती, अतः